श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम ध्यानम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अथ पाठारम्भः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्युर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतो भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चाचर्यन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्त्वमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरचनेच्चनेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वस्सर्वशिवस्थाणुर्भूतारिनिधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्त्वविदो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः
ईश्वरो विक्रमी धर्मी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहप संवत्सर व्यालो प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्ध सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमना सत्य समात्मा संमितं समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिर्शुचिस्रवाः अमृत शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्ट चतुर्भुजः भ्राजिर्विष्णुभोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रसंग्रहः सर्गो हृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् मेयात्मा महादृधिक महेश्वासो महीभर्ता श्रीनिवासः शताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपार्पद्मनाभः प्रजापतिः अमृत्यो सर्वदिक्सिंहः सन्धाता सन्धिन्मान् शिरः अजो दुर्मर्षणः शास्ता विष्णुरात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्रग्मी वाचस्पतिरुदारधिः अग्रणिर्ग्रामणी श्रीमान्यो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः प्रमर्दनः अहसंवर्तको बहनिरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिग्विश्वभिग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रयेमात्मा विशिष्ट तीर्थकृच्छुचिः सिद्धार्थ सिद्धसंकल्प सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो सुदुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सुप्रविष्टः प्रकाशनः ओजस्तेजोतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रार्सुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिर्कृतयुगोर्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्र हितनन्दजित् इष्टो विशिष्ट सृष्टे स शिखिण्डी निहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठान मनप्रमत्तमप्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः
वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत महर्षिवृद्धात्मा महाक्षो गरुणध्वजः अतुलः शरभो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मितासनः उद्भवक्षोभणदेव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परद्धिर्परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुर्सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारोस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाक्रोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोर्भूधर्मव्यूहो महामखः नक्षत्रेर्नेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञैज्यो महेज्यश्च क्रतुश्चत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रता सुमुखा सूक्ष्म सुधोषा सुहृदस्मृत मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्याप्ति नैकात्मा नैककर्मकृत वत्सरो वत्सलो वशी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्त रक्षमक्षरमक्षरम् अविज्ञात्मा सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोम पुरुषित्तिर्पुरुषोत्तमः विनयो जय सत्यसन्धो दासारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निजीरतन्तात्मा महोदधोऽन्तकः अहो महाजः स्वाभ्यायो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महासिंहः कृतान्तकृत महावराहो गोविन्द सुखेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाश्वाङ्गोजितो कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृष्टसविदिव्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं पृथग सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमवृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीद श्रीद श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः
स्वच्छ स्वंग सतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वचक्षुरनिशे शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अचिर्समानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमि या वीर शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मग्रज ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वान् महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिश्रोतारणप्रियः पूर्णः पुरहिता पुण्यः पुण्यकीर्तिर्ननामयः मनोवजस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदुवासुदेवो वसुर्वसुमनाहविः सद्गते सत्कृते सत्ता सद्भूति सत्परायणः सूरसोनो यजुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्मूर्तिदीप्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्ति सनातनः एकोनैकः सवाकं किं यत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वराचं चन्दनाङ्गदी वीरः विषमः शून्यो घृतासी अचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषोधितधरः सर्वशस्त्रभृताम्बरः परग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतंतुर्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्ननाभः सुलोचनः अर्को वाजसना श्रृंगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीर्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दो पर्जन्यो पावनो नीलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः शुभ्रता सिद्धः शत्रुजिच्छत्रुनाशनः न्योग्रोदुम्बोस्त्वदष्टाणुरान्ध्रनिषूदनः सहस्रचार्तिर्सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघश्चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतः सुधृतः स्वास्य प्राङ्वशो वंशवर्धनः भारकृत्कथितो योगी योगी सर्वकामदः आश्रमाश्रमणं क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजितः सर्वसहो नियमो यमः सत्वान् सात्विकप्रिय सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्यो प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभिर्विभुः रविर्विरोचनः सूर्य सवितारविलोचनः अनंतो हृत उद्भोक्ता सुखदो नैकग्रोग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतम कपिल कपिरव्ययः
स्वस्ति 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 दक्षिणः अरौद्र कुंडली चक्री विक्रम्योर्जित शासनः सप्ताधिक सप्तसहस्रशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिण क्षमिणाम्बरः विद्वत्तमो वीतभय पुण्यश्रमण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितर्मन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्माविर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणद प्रणव प्रण प्रमाणं प्राणनिलय प्राणभिप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्वरुस्वार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञभावनः यज्ञभृग्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञादिर्यज्ञुहन्मण्डनादतैव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिसः पापनाशनः शङ्खवृन्नन्दकी चक्री सार्गधनुमा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रणायुध ॐ नम इति अधफलश्रुतिः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुयात् नित्यं यशश्चापरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वतो मुत्रेण्यश्च मानवः वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्य स्यात् शूद्रः सुग्नमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म धर्मार्थी चार्थमाप्नुयात् कामन्वान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्मानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् इमं यशः प्राप्नोति विपुलं ज्ञातिप्राध्यान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यमुत्तमं नैवयं क्वचिदान्नोति वीर्यं तेजश्च विञ्जति भवत्योगो द्युतिमान् बलरूपनुगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येनापन्न आपदः दुर्गाण्डत्रिविद्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापसुबुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानां शुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधिर्भयं नैवोपजायते नमस्तमधीयान श्रद्धा भक्तिसमन्वितः युज्येदात्मसुखशान्ति सीदति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्कनक्षत्राखं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण वृधितानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकायान्यु क्षेत्रज्ञ एव च सर्वागमनमाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाज्जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनम् एको विष्णुर्महद्भूतं पृथगान् भूतान् निर्णयकशः
त्रीलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेदिच्छेत् पुरुषः श्रेयं प्राप्नुः सुखानि च विश्वेरमजं देवं जगत प्रभवाप्ययं भजन्ति ये पुष्कराक्षं नयते यान्ति पराभवम्। ओम तत्सदिति श्रीमहाभारते सदसहस्राङ्ग्यां संहितायां वैयासिकमानुशासनिके पर्वणि भेददृष्टिसंवादे विष्णोर्दिवसहस्रनाम स्तोत्रं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन पाठेन कर्मणा भगवान् विष्णुः प्रीयतां न मम।